अथ द्वितीयोऽध्यायः श्रीमद्भगवद्गीता। संजय उवाच तं तथा कृपयाभीष्टम् अश्रुपूर्णाकुलेक्षणं विषीदन्तमिदं वाक्यम् उवाच मधुसूदन। श्रीभगवानुवाच कुतस्त्वाकस्मिन्मिदं विस्मे समुपस्थितम् अनार्यजुष्टम् अस्वर्गम् अकीर्तकर अर्जुन। क्लैब्यं मास्मागमः पार्थ नेतत्तुपपद्यते क्षुद्रं हृदय दौर्बल्यं त्यक्तोत्तिष्ठ परं तप। अर्जुन उवाच कथं भीष्ममहं संख्ये द्रोणं च मधुसूदनः इषुविप्रतियोत्स्यामि पूजाहारवरिसूदन। गुरून् हत्वा हि महानुभावा कुश्रेयो भोक्तुं भैक्षमपि यलोके हत्वार्थकामास्तु गुरूनिहेव भुञ्जीय भोगान् रुधिरप्रदिग्धान् न चैतद्विघ्नः कतरन्नो गरीयो यद्वा जयेम यदि वा नु जयेयुः यानेव हत्वा न जिजीविषामस्तेव स्थिताः प्रमुखे धार्तराष्ट्राः कापर्ण उपहस्वभावः प्रक्ष्यामि त्वां धर्मसम्मूढचेतः यच्छ्रेयस्यानिश्चिन्तं ब्रूहि तन्मे शिष्यस्तेऽहं स्वादिमां त्वां प्रपन्नं न हि प्रपश्यामि ममापनुद्यात् उच्छेकमोक्षोषणमिन्द्रियाणाम् अवाप्य भूमा वसपत्नरिद्यं राज्यं सुराणामपि चाधिपत्यम्। संजय उवाच एवमुक्ता हृषीकेशं गुडाकेशः परं तपः न योत्सीति गोविन्द मुक्त्वा तूष्णीं बभूवः। तमुवाच हृषीकेशः प्रहसिन्नवभारतः सेनयोरुभयोर्मध्ये विषीदन्तमिदं वचः। श्रीभगवानुवाच अशोच्यानन्वशोचसत्वं प्रज्ञावादांश भाससे गतासु न गतासूंश्च नानुशोचन्ति पंडितः न तवेवाहं जातु नासं न तवं नेमे जनाधिपः न चैव न भविष्यामः सर्वैर्वयमतः परम् देहिनोऽस्मिन् यथा देहे कौमारं यौवनं जरा तथा देहान्तरप्राप्तिर्धीरस्तत्र न मुह्यति मात्रा स्पर्शास्तु कौन्तेय शीतोष्णसुखदुःखदाः आगमापायनो नित्यान् तान् तितिक्षस्व भारतः यं हीना व्यथयन्ते ते पुरुषं पुरुषर्षभ समदुःखसुखं धीरं सोमृतत्वाय कल्पते नासतो विद्यते भावो न भावो विद्यते सतः उभयोरपि दृष्टान्तस्त्वं योस्तत्त्वदर्शिभिः अविनाशी तु तद्विद्धि येन सर्वमिदं ततं विनाशमभ्यमस्य स्यात् न कश्चित् कर्तुमर्हति अन्तवन्त इमे देहा नित्यस्योक्ता शरीरिणः अनाशिनो अप्रमेयस्य तस्मात् युध्यस्व भारतः या एनं वेत्ति हन्तारं यश्चन्ये मन्यते हतम् उभौ तो नाभिजानीतो नायं हन्ति न हन्यते न जायते म्रियते वा कदाचिन् नायं भूत्वा भविता वा न भूयः अजो नित्यः शाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे वेदाविनाशिनं नित्यं या एनम् अजम् अव्ययम्
कथं स पुरुषः पार्थ कं घातयति हन्तिकं वाशांसि हीनानि यथा विहाय नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णानि अन्यानि संयाति नवानि देहि नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावकः न चैनं क्लेदयन्त्यापो न शोषयति मारुतः अक्षेदम् अदायोऽहम् अक्लेदम् अशोष एव च नित्यः सर्वगतः स्थारुण् अचलोऽयं सनातनः अव्यक्तोऽयम् अचिन्त्योऽयम् अविकार्योऽयं मुच्यते तस्मादेव विदत्वेनं नानुशोचितमहर्षि अथ चैनं नित्यजातं नित्यं वा मन्यसे मृतं तथापि त्वं महाबाहो नैवं शोचति महर्षि जातस्य हि ध्रुवो मृत्युर्ध्रुवं जन्म मृतस्य च तस्माद् परिहार्येऽर्थेर्न त्वं शोचति महर्षि अव्यक्तादीनि भूतानि व्यक्तमध्यानि भारत अव्यक्तनिधनान्येव तत्र का परिदेवना आश्चर्यवत् पश्यति कश्चिदेनमाश्चर्यवद्वदति तथैव चान्यः आश्चर्यवच्चेनमन्यः शृणोति श्रुत्वापि येनं वेद न चैव कश्यति देहि नित्यम् अबोध्ययम् देहे सर्वस्य भारतः तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि स्वधर्ममपि चावेक्ष्य न विकम्पितुमर्हसि धर्माद्धियुद्धाश्रेयो यत्क्षत्रियस्य विद्यते यद्रक्षया चोपपन्नं स्वर्गद्वारमवाप्नुवतं सुखिनः क्षत्रियः पार्थ लभन्ते युद्धमीदृशम् अथ चेत्त्वमिमं धर्म्यं सङ्ग्रामं न करिष्यसि तथा स्वधर्मं कीर्तिं च हित्वा पापमवाप्स्यसि अकीर्तिं चापि भूतानि कथयिष्यन्ति तेऽव्ययां सम्भवा वित्तस्य च कीर्तिर्मरणादितिरिच्यते अवाच्यवादांश बहून् वदिष्यन्ति तवाहितः निन्दन्स तत्सामर्थ्यं ततो दुःखतरं नु किम हतो वा प्राप्स्यसि स्वर्गं जित्वा वा भोक्ष्यसे महीम् तस्माद् उद्दिष्ट कौन्तेय युध्याये कृतनिश्चयः सुखदुःखे समाकृत्वा लाभालाभौ जयाजयौ ततो युध्याय युज्यस्व नैवं पापमवाप्स्यसि एषा ते हितः सांख्ये बुद्धिर्योगे त्वमा शृणु बुद्धया युक्तयो यया पार्थ कर्मबन्धं प्रहास्यसि नेहाभिक्रमनाशोऽस्ति प्रत्यवायो न विद्यते स्वल्पमस्य धर्मस्य त्रायते महतो भयात् व्यवसायत्मिका बुद्धिरेके कुरु नन्दनः बहुशाखा हनन्ताश्च बुद्धयो व्यासायिनां यामिमां पुष्पितां वाचं प्रवदन्त्यविपश्यतः वेदवादरतः पार्थ नान्यदस्तीति वादिनः कामात्मानः स्वर्गपरा जन्मकर्मफलप्रदां क्रियाविशेषबहुलां भोगैश्वर्यगतिं प्रति भोगैश्वर्यप्रसक्तानां तथा पहत चेतसां व्यवसायित्मिका बुद्धि समाधौ न विधीयते त्रैगुण्यविषया वेदा निस्त्रैगुण्यो भवार्जुन निर्द्वन्द्वो नित्यसत्त्वस्थो निर्योगक्षेम आत्मवान् यावानर्थोदपाने सर्वतः समप्लोदुके तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः कर्मण्यवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्भूर्मा ते सङ्गस्तो अकर्मणि योगस्ते कुरु कर्माणि
संगम त्यक्ता धनंजय सिद्ध असिद्धयो समो भूत्वा समत्वं योग उच्यते दूरेण ह्यवरं कर्म बुद्धियोगान् धनंजय बुद्धौ शरणम् अभिच्छ कर्पणा फलहेतवः बुद्धियुक्तो जहातीह उभय सुकृत दुष्कृतै तस्माद् योगाय युज्यस्व योग कर्मसु कौशलम् कर्मजं बुद्धियुक्ता हि फलं त्यक्ता मनीषिणः जन्मबन्ध विनुर्मुक्तः पदं गच्छन्ति नामयम् यदा ते मोहकलिलं बुद्धिर्व्यतिरिष्यति तदा गन्तांसि निर्वेदं श्रोतव्यस्य श्रुतस्य च श्रुतिविप्रतिपन्ना ते यदा स्थास्यति निश्चला समादावचला बुद्धिस्तथा योगमवाप्स्यसि अर्जुन उवाच स्थितप्रज्ञस्य का भाषा समाधिस्तस्य केशवः स्थितधि किं प्रभाषेत किमासीत ब्रजेत किं श्री भगवान उवाच प्रजहाति यदा कामान् सर्वान् पार्थ मनोगतान् आत्मन्येवात्मना तुष्टः स्थितप्रज्ञस्तदोच्यते दुःखेषु नुद्विग्नमनः सुखेषु विगतस्पृहा वीतरागभयक्रोधः स्थितधीर्मुनिरुच्यते या सर्वत्राणाभिस्नेयात् तत्तत्प्राप्य शुभाशुभं नाविन्दन्ति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठता यदा संहरते चायं कूर्मोऽङ्गानीव सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यस्तस्य प्रज्ञा प्रतिष्ठता विषया विनिवर्तन्ते निहारास्य देहिनः रसवर्जं रसोऽप्यस्य परं दृष्ट्वा निवर्तते यततो ह्यापि कौन्तेय पुरुषस्य विपश्यतः इन्द्रियाणि प्रमाथीनि हरन्ति प्रसभं मनः तानि सर्वाणि संयम्य युक्त आसीत् मत्परः वशे हि यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठता ध्यायतो विषयान् पुंसा संगस्तेषु पुजायते संगात् संजायते कामः कामात् क्रोधो विजायते क्रोधाद् भवति सम्मोहः सम्मोहात् स्मृतिविभ्रमः स्मृतिभ्रंशात् बुद्धिनाशो बुद्धिनाशात् प्रणश्यति रागद्वेषवियुक्तेस्तु विषयानिन्द्रियैश्चरन् आत्मवश्यैर्विधेयात्मा प्रसादामधिगच्छति प्रसादे सर्वदुःखानां हानिरस्योपजायते प्रसन्नचेतसो ह्याशु बुद्धिपर्यवतिष्ठते नास्ति बुद्धिर्युक्तस्य न चायुक्तस्य भावना न चाभावायत शान्तिरशान्तस्य कुतं सुखः इन्द्रियाणां हि चरतां यन्मनोनुविधीयते तदस्य हरति प्रज्ञानां वायुर्नावामि भावमसि तस्मादस्य महाबाहो निगृहीतानि सर्वशः इन्द्रियाणेन्द्रियार्थेभ्यस्तस्य प्रज्ञा प्रतिष्ठता या निशा सर्वभूतानां तस्यां जागृति संयमी यस्यां जागृति भूतानि सा निशा पश्यतो मुने आपूर्यमाणम् अचलं प्रतिष्ठं समुद्रमापः प्रविशन्ति यद्वत् तद्वत् कामायं प्रविशन्ति सर्वे स शान्तिमाप्नोति न कामकामी विहाय कामान् सर्वान् उपमांश्चरित निःस्पृहः निर्ममो निरहङ्कारः सा शान्तिमधिगच्छति एषा ब्राह्मी स्थितिः पार्थ नैनां प्राप्य विमुह्यति स्थित्वास्मात्कालेऽपि ब्रह्मनिर्माणं रक्षति। ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे सांख्ययोगो नाम द्वितीयोऽध्यायः। कृष्णाय वासुदेवाय हरये परमात्मने
प्रणतक्लेशनाशाय गोविन्दाय नमो नमः।